श्रीसनत्कुमारसंहितायां श्रीरामस्तवराजः श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीरामचन्द्राय नमः। श्रीसद्गुरुपरमात्मने नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। शरणागतदीनार्त परित्राणपरायणः सर्वस्यार्तिहरदेव हे श्रीराम नमोऽस्तु ते। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ॐ अस्य श्रीरामचन्द्रस्तवराजस्तोत्रमन्त्रस्य सनत्कुमार ऋषिः, अनुष्टुप् छन्दः, श्रीरामो देवता, श्रीसीताबीजं, हनुमानशक्तिः, श्रीरामप्रीत्यर्थे जपे विनियोगः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अथ ध्यानम्। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने संस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनीन्द्रैः परं व्याख्यातं भरतादिभिः परिवृतं रामं भजे श्यामलम्। इति ध्यानम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सूत उवाच। सर्वशास्त्रार्थतत्त्वज्ञं व्यासं सत्यवती सुतं धर्मपुत्रः प्रहृष्टात्मा प्रत्युवाच मुनीश्वरम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। युधिष्ठिर उवाच। भगवन् योगिनां श्रेष्ठ सर्वशास्त्रविशारद किं तत्त्वं किं परैजाप्यं किं ध्यानं मुक्तिसाधनम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रोतुमिच्छामि तत्सर्वं ब्रूहि मे मुनिसत्तम। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वेदव्यास उवाच। धर्मराज महाभाग शृणु वक्ष्यामि तत्त्वतः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। यत्परं यद्गुणातीतं यज्ज्योतिरमलं शिवं तदेव परमं तत्त्वं कैवल्यपदकारणम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीरामेति परं जाप्यन् तारकं ब्रह्मसंज्ञकं ब्रह्महत्यादिपापघ्नम् इति वेदविदो विदुः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीराम रामेति जना ये जपन्ति च सर्वदा तेषां भुक्तिश्च मुक्तिश्च भविष्यति न संशयः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। स्तवराजः पुरा प्रोक्तो नारदेन च धीमता तत्सर्वं सम्प्रवक्ष्यामि हरिध्यानपुरस्सरम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो। भूयो नमाम्यहम्। तापत्रयाग्निशमनं सर्वाघौघविनिकृन्तनं दारिद्र्यदुःखशमनं सर्वसम्पत्करं शिवम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। विज्ञानफलदं दिव्यं मोक्षैकफलसाधनं नमस्कृत्य प्रवक्ष्यामि रामं कृष्णे जगन्मयम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अयोध्यानगरे रम्ये रत्नमण्डपमध्यगे स्मरेत्कल्पतरोर्मूले रत्नसिंहासनं शुभम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। तन्मध्येष्टदलं पद्मं नानारत्नैश्च वेष्टितं स्मरेन्मध्ये दाशरथिं सहस्रादित्यतेजसम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भानुकोटिप्रतीकाशं किरीटेन विराजितं रत्नग्रेवेयकेयूर रत्नकुण्डलमण्डितम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। पितुरङ्कगतं रामम् इन्द्रनीलमणिप्रभं कोमलाङ्गं विशालाक्षं विद्युद्वर्णाम्बरावृतम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। रत्नकङ्कणमञ्जीरं कटिसूत्रैरलङ्कृतं श्रीवत्सकौस्तुभोरस्कं मुक्ताहारोपशोभितम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। दिव्यरत्नसमायुक्तं मुद्रिकाभिरलङ्कृतं राघवं द्विभुजं बालं राममीषत्स्मिताननम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। तुलसीकुन्दमन्दार पुष्पमाल्यैरलङ्कृतं कर्पूरागुरुकस्तूरी दिव्यगन्धानुलेपनम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। योगशास्त्रेष्वभिरतै योगेशं योगदायकं सदा भरतसौमित्री शत्रुघ्नैरुपशोभितम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। विद्याधरसुराधीशं सिद्धगन्धर्वकिन्नरैः योगीन्द्रैर्नारदाद्यैश्च स्तूयमानमहर्निशम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। विश्वामित्रवसिष्ठादि मुनिभिः परिसेवितं सनकादिमुनिश्रेष्ठैर्योगिवृन्दैश्च सेवितम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। रामं रघुवरं वीरं धनुर्वेदविशारदं मङ्गलायतनं देवं रामं राजीवलोचनम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वशास्त्रार्थतत्त्वज्ञम् आनन्दकरसुन्दरं कौशल्यानन्दनं रामं धनुर्बाणधरं हरिम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। एवं संचिन्तयन् विष्णुः यज्ज्योतिरमलं विभुं प्रहृष्टमानसो भूत्वा मुनिवर्यः स नारदः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वलोकहितार्थाय तुष्टाव रघुनन्दनं कृताञ्जलिपुटो भूत्वा चिन्तयन्नद्भुतं हरिम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। यदेकं यत्परं नित्यं यदनन्तं चिदात्मकं यदेकं व्यापकं लोके तद्रूपं चिन्तयाम्यहम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। विज्ञानहेतुं विमलायताक्षं प्रज्ञानरूपं स्वसुखैकहेतुं श्रीरामचन्द्रं हरिमादिदेवं परात्परं राममहं भजामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। कविं पुराणं पुरुषं पुरस्तात् सनातनं योगिनमीशितारम् अणोरणीयां समनन्तवीर्यं प्राणेश्वरं राममसौ ददर्श। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। नारद उवाच। नारायणै जगन्नाथम् अभिरामै जगत्पतिं कविं पुराणं वागीशं रामं दशरथात्मजम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। राजराजं रघुवरं कौशल्यानन्दवर्धनं भर्गं वरेण्यं विश्वेशं रघुनाथै जगद्गुरुम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सत्यं सत्यप्रियं श्रेष्ठै जानकीवल्लभं विभुं सौमित्रीपूर्वजं शान्तं कामदं कमलेक्षणम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आदित्यं रविमीशानै घृणिं सूर्यमनामयम् आनन्दरूपिणं सौम्यं राघवं करुणामयम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। जामदग्न्यन्तपोमूर्तिं रामं परशुधारिणं वाक्पतिं वरदं वाच्यं श्रीपतिं पक्षिवाहनम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीशार्ङ्गधारिणं रामै चिन्मयानन्दविग्रहं हलदृग्विष्णुमीशानं बलरामं कृपानिधिम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीवल्लभं कृपानाथै जगन्मोहनमच्युतं मत्स्यकूर्मवराहादि रूपधारिणमव्ययम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वासुदेवै जगद्योनिम् अनादिनिधनं हरिं गोविन्दं गोपितं विष्णुं गोपीजनमनोहरम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। गोगोपालपरिवारं गोपकन्यासमावृतं विद्युत्पुञ्जप्रतीकाशं रामं कृष्णै जगन्मयम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। गोगोपिकासमाकीर्णौ वेणुवादनतत्परं कामरूपं कलावन्तं कामिनी कामदं विभुम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। मन्मथं मथुरानाथं माधवं मकरध्वजं श्रीधरं श्रीकरं श्रीशं श्रीनिवासं परात्परम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भूतेशं भूपतिं भद्रं विभूतिं भूतिभूषणं सर्वदुःखहरं वीरं दुष्टदानववैरिणम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीनृसिंहमहाबाहुं महान्तं दीप्ततेजसं चिदानन्दमयं नित्यं प्रणवै ज्योतिरूपिणम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आदित्यमण्डलगतं निश्चितार्थस्वरूपिणं भक्तप्रियं पद्मनेत्रं भक्तानामीप्सितप्रदम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। कौशल्येयं कलामूर्तिं काकुत्स्थं कमलाप्रियं सिंहासने समासीनं नित्यव्रतमकल्मषम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। विश्वामित्रप्रियं दान्तं स्वदारनियतव्रतं यज्ञेशं यज्ञपुरुषं यज्ञपालनतत्परम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सत्यसन्धैजितक्रोधं शरणागतवत्सलं सर्वक्लेशापहरणं विभीषणवरप्रदम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। दशग्रीवहरं रौद्रं केशवं केशिमर्दनं वालिप्रमथनं वीरं सुग्रीवेप्सितराजदम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। नरवानरदेवैश्च सेवितं हनुमत्प्रियं शुद्धं सूक्ष्मं परं शान्तं तारकं ब्रह्मरूपिणम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वभूतात्मभूतस्थं सर्वाधारं सनातनं सर्वकारणकर्तारं निदानं प्रकृतेः परम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। निरामयन् निराभासन् निरवध्यन् निरञ्जनं नित्यानन्दं निराकारम् अद्वैतं तमसः परम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। परात्परतरं तत्त्वं सत्यानन्दैचितात्मकं मनसा शिरसा नित्यं प्रणमामि रघुत्तमम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सूर्यमण्डलमध्यस्थं रामं सीतासमन्वितं नमामि पुण्डरीकाक्षं अमेयं गुरुतत्परम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। नमोऽस्तु वासुदेवाय ज्योतिषां पतये नमः। नमोऽस्तु रामदेवाय जगदानन्दरूपिणे। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। नमो वेदान्तनिष्ठाय योगिने ब्रह्मवादिने मायामयनिरस्ताय प्रपन्नजनसेविने। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वन्दामहे महेशानै चण्डकोदण्डखण्डनं जानकीहृदयानन्द वर्धनं रघुनन्दनम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। उत्फुल्लामलकोमलोत्पलदल श्यामाय रामाय ते कामाय प्रमदा मनोहरगुण ग्रामाय रामात्मने। योगारूढमुनीन्द्रमानससरो हंसाय संसारविद्वंसाय स्फुरदोजसे रघुकुलो तंसाय पुंसे नमः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भवोद्भवं वेदविदां वरिष्ठम् आदित्यचन्द्रानलसुप्रभावं सर्वात्मकं सर्वगतस्वरूपं नमामि रामं तमसः परस्तात्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। निरञ्जनं निष्प्रतिमं निरीहं निराश्रयं निष्कलमप्रपञ्चं नित्यं ध्रुवं निर्विषयस्वरूपं निरन्तरं राममहं भजामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भवाब्धिपोतं भरताग्रजन्तं भक्तप्रियं भानुकुलप्रदीपं भूतत्रिनाथं भुवनाधिपत्यं भजामि रामं भवरोगवैद्यम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वाधिपत्यं समराङ्गधीरं सत्यैचिदानन्दमयस्वरूपं सत्यं शिवं शान्तिमयं शरण्यं सनातनं राममहं भजामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। कार्यक्रियाकारणमप्रमेयं कविं पुराणं कमलायताक्षं कुमारवेद्यं करुणामयन्तं कल्पद्रुमं राममहं भजामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्रैलोक्यनाथं सरसीरुहाक्षं दयानिधिं द्वन्द्वविनाशहेतुं महाबलं वेदनिधिं सुरेशं सनातनं राममहं भजामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वेदान्तवेद्यं कविमीशितारं अनादिमध्यान्तमचिन्त्यमाद्यम् अगोचरं निर्मलमेकरूपं नमामि रामं तमसः परस्तात्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अशेषवेदात्मकमादिसंज्ञम् अजं हरिं विष्णुमनन्तमाद्यम् अपारसंवित्सुखमेकरूपं परात्परं राममहं भजामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। तत्त्वस्वरूपं पुरुषं पुराणं स्वतेजसा पूरितविश्वमेकं राजाधिराजं रविमण्डलस्थं विश्वेश्वरं राममहं भजामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। लोकाभिरामं रघुवंशनाथं हरिचिदानन्दमयं मुकुन्दम् अशेषविद्याधिपतिं कवीन्द्रं नमामि रामं तमसः परस्तात्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। योगीन्द्रसङ्घैश्च सुसेव्यमानन् नारायणं निर्मलमादिदेवं नतोऽस्मि नित्यै जगदेकनाथम् आदित्यवर्णं तमसः परस्तात्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। विभूतिदं विश्वसृजं विराजं राजेन्द्रमीशं रघुवंशनाथम् अचिन्त्यमव्यक्तमनन्तमूर्तिं ज्योतिर्मयं राममहं भजामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अशेषसंसारविकारहीनम् आदित्यगं पूर्णसुखाभिरामं समस्तसाक्षिं तमसः परस्तान् नारायणं विष्णुमहं भजामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। मुनीन्द्रगुह्यं परिपूर्णकामं कलानिधिं कल्मषनाशहेतुं परात्परं यत् परमं पवित्रं नमामि रामं महतो महान्तम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। ब्रह्मा विष्णुश्च रुद्रश्च देवेन्द्रो देवतास्तथा आदित्यादिग्रहाश्चैव त्वमेव रघुनन्दन। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। तापसा ऋषयः सिद्धाः साध्याश्च मरुतस्तथा विप्रा वेदास्तथा यज्ञाः पुराणं धर्मसंहिताः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वर्णाश्रमास्तथा धर्मा वर्णधर्मास्तथैव च यक्षराक्षसगन्धर्वा दिक्पाला दिग्गजादयः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सनकादिमुनिश्रेष्ठास्त्वमेव रघुपुङ्गव वसवोऽष्टौ त्रयः काला रुद्रा 11 स्मृताः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। तारकादशदिक्चैव त्वमेव रघुनन्दन सप्तद्वीपाः समुद्राश्च नगा नद्यस्तथा द्रुमाः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। स्थावरा जङ्गमाश्चैव त्वमेव रघुनायक देवतिर्यग्मनुष्याणां दानवानां तथैव च। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। माता पिता तथा भ्राता त्वमेव रघुवल्लभ सर्वेषां त्वं परं ब्रह्म त्वन्मयं सर्वमेव हि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमक्षरं परं ज्योतिस्त्वमेव पुरुषोत्तम त्वमेव तारकं ब्रह्म त्वत्तोऽन्यन्येव किञ्चन। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। शान्तं सर्वगतं सूक्ष्मं परं ब्रह्म सनातनं राजीवलोचनं रामं प्रणमामि जगत्पतिम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीव्यास उवाच। ततः प्रसन्नः श्रीरामः प्रोवाच मुनिपुङ्गवं तुष्टोऽस्मि मुनिशार्दूल वृणीष्व वरमुत्तमम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीनारद उवाच। यदि तुष्टोऽसि सर्वज्ञ श्रीराम करुणानिधे त्वन्मूर्तिदर्शनेनैव कृतार्थोऽहं च सर्वदा। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। धन्योऽहं कृतकृत्योऽहं पुण्योऽहं पुरुषोत्तम अद्य मे सफलै जन्म जीवितं सफलै च मे। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अद्य मे सफलं ज्ञानम् अद्य मे सफलं तपः अद्य मे सफलं कर्म त्वत्पादाम्भोजदर्शनात्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अद्य मे सफलं सर्वं त्वन्नामस्मरणं तथा त्वत्पादाम्भोरुहद्वन्द्व सद्भक्तिं देहि राघव। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीव्यास उवाच। ततः परमसम्प्रीतः स रामः प्राह नारदं मेघगम्भीरया वाचा धन्वी विजितमन्मथः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीराम उवाच। मुनिवर्य महाभाग मुने त्विष्टं ददामि ते यत्त्वया चेप्सितं सर्वं मनसा तद्भविष्यति। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। नारद उवाच। वरन्न याचे रघुनाथ युष्मत् पादाब्जभक्तिः सततं ममास्तु। इदं प्रियन्नाथ वरं प्रयाचे पुनः पुनस्त्वामिदमेव याचे। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीव्यास उवाच। इत्येवमीडितो रामः प्रादात् तस्मै वरान्तरं वीरो रामो महातेजाः सच्चिदानन्दविग्रहः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। अद्वैतममलं ज्ञानं स्वनामस्मरणं तथा अन्तर्दधौ जगन्नाथः पुरस्तस्तस्य राघवः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। इति श्रीरघुनाथस्य स्तवराजमनुत्तमं सर्वसौभाग्यसम्पत्तिदायकं मुक्तिदं शुभम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। कथितं ब्रह्मपुत्रेण वेदानां सारमुत्तमं गुह्याद्गुह्यतमं दिव्यं तव स्नेहात् प्रकीर्तितम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। यः पठच्छृणुयाद्वापि त्रिसन्ध्यं श्रद्धयान्वितः ब्रह्महत्यादिपापानि तत्समानि बहूनि च। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। स्वर्णस्तेयं सुरापानं गुरुतल्पयुतानि च गोवधाद्युपपापानि ह्यनृतात् सम्भवानि च। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वैः प्रमुच्यते पापैः कल्पायुतशतोद्भवैः मानसं वाचिकं पापं कर्मणा समुपार्जितम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीरामस्मरणेनैव तत्क्षणान्नश्यति ध्रुवम्। इदं सत्यमिदं सत्यं सत्यमेतदिहोच्यते। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। रामः सत्यं परं ब्रह्म रामात् किञ्चिन्न विद्यते तस्माद् रामस्वरूपं हि सत्यं सत्यमिदं जगत्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सूत उवाच। श्रीरामचन्द्र रघुपुङ्गवराजवर्य राजेन्द्र राम रघुनायक राघवेश राजाधिराज रघुनन्दन रामभद्र दासोऽहमद्य भवतः शरणागतोऽस्मि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने संस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनीन्द्रैः परं व्याख्यातं भरतादिभिः परिवृतं रामं भजे श्यामलम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। रामं रत्नकिरीटकुण्डलयुतं केयूरहारान्वितं सीतालङ्कृतवामभागममलं सिंहासनस्थं विभुं सुग्रीवादिहरीश्वरैः सुरगणैः संसेव्यमानं सदा विश्वामित्रपराशरादिमुनिभिः संस्तूयमानं प्रभुम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सकलगुणनिधानै योगिभिः स्तूयमानं भुजविजितसमानं राक्षसेन्द्रादिकालम् अहितनृपभयानं सीतया शोभमानं स्मरहृदयविमाने ब्रह्मरामाभिधानम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। रघुवर तव मूर्तिर्मामके मानसाब्जे नरकगतिहरन्ते नामधेयं मुखे मे अनिशमतुलभक्त्या मस्तकं त्वत्पदाब्जे भवजलनिधिमग्नं रक्ष मामार्तबन्धो। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। रामरत्नमहं वन्दे चित्रकूटपतिं हरिं कौशल्याशुक्तिसम्भूतै जानकीकण्ठभूषणम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। विमलकमलनेत्रं विस्फुरन्नीलगात्रं तपनकुलपवित्रं दानवध्वान्तमित्रं भुवनकुलचरित्रं भूमिपुत्रीकलत्रम् अमितगुणसमुद्रं रामचन्द्रं नमामि। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। इति श्रीसनत्कुमारसंहितायां नारदोक्तं श्रीरामचन्द्रस्तवराजस्तोत्रं सम्पूर्णम्। श्रीसीतारामचन्द्रार्पणमस्तु।